प्रिय मित्रों, भगवान श्री हरि विष्णु के 1000 नामों की महिमा अवर्णनीय है। श्री विष्णु सहस्त्र नाम का पाठ करने वाले व्यक्ति को यश, सुख, ऐश्वर्य, संपन्नता, सफलता, आरोग्य एवं सौभाग्य प्राप्त होता है। विष्णु सहस्त्र नाम का जाप अथवा इस सहस्त्र नाम के श्रवण मात्र से ही व्यक्ति के सभी मनोकामनाओं की पूर्ति होती है। हरि ओम। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। व्यासं वसिष्ठनत्तारं शक्तेः पौत्रकल्मषः पराशरात्मजं वन्दे सुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधिये वसिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तवनं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं व्यापेकं परायणं तुवन्तं कङ्कमर्चन्तः प्राप्नुयुर्मानवाः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपेमुच्यते जन्तु जन्मसंसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सतोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम्। ध्यायनं स्तुवन्नमस्यंस यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिगो भवेत्। ब्रह्मणं सर्वधर्मज्ञं लोकानं कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यस्य भक्त्या पुण्डरीकाक्षं तवैर्चिन्नरः सदा। परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं दैवतानां च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानाश्च जगन्नाथश्च भूपते। विष्णुर्नाम सहस्रं मे शृणुपापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिनाम्ना सहस्रस्य देवव्यासो महामुनिः छन्दोनुष्टुप् तथा देवो भगवान् देवकीसुतः। अमृतांशुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामा हृदयं तस्य शान्त्यर्थे विनियोज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यानां नमामि पुरुषोत्तमम्। श्रीवेदव्यास उवाच ओम अस्य श्रीविष्णु दिव्यसहस्रनाम स्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः। श्रीमहाविष्णुः परमात्मनः श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरिति बीजं देवकीनन्दनसृष्टेति शक्तिः उद्भवक्षोभणो देव इति परमो मन्त्रः। शङ्खभृन्नन्दकी चक्रितकीलकं सार्गं धन्वा गदाधारम् इत्यस्त्रं रथाङ्गपाणिरक्षोभ्य इति नेत्रं त्रिसामा सामगः समेति कवचम् आनन्दं परं ब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं। श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः। अथ ध्यानम्। ओम शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगविद्यानिगम्यं वन्दे विष्णुभवभयहरं सर्वलोकैकनाथं। मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोभासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे शशङ्खचक्रकरिटी कुण्डलं सपीतवक्त्रं सरसीरुहेक्षणं
सहारवक्षलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनम् अम्बुदस्याम मायाताक्षमङ्गलं कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मणीं सत्यभामाभ्यां सहितं कृष्णमाश्रये। स्तोत्रं हरिः ॐ। विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभु भूतकृद्भूतभवो भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च पूत्यानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधान पुरुमेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणु भूतादिर्निधिरव्ययः सम्भवो भवनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कारोक्ष महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषिकेश पद्मनाभो मरः प्रभु विश्वकर्मा मनुस्त्वष्टा स्थविष्ठो स्थवीरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्ष प्रदर्दनः प्रभुतस्त्रिकुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुदत्तमो दुराधर्ष कृतज्ञः कृतिरात्मवान् सुरेशः शरणः शर्म विश्वरेतः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकरी रमेयात्मा सर्वयोग विनस्तृतः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बर्भु विश्वयोनि शुचिस्रवः अमृतः शाश्वतः स्थारुर्वारारोहो महातपः सर्वगः सर्वविद्भानु विश्वक्सेनो जनार्दनः वेदो वेदविद्व्यङ्गो वेदाङ्गो वेदविकविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दृष्ट चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसु उपेन्द्रो वामनः प्रांशुर्मोघः शुचिरुचिर्जितः अनीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वेद्यः सदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् मेयात्मा महादृग्भिक महेश्वासो महिर्भर्ता श्रीनिवासः शताङ्गति अनिरुद्धः सुरानन्दो गोविन्द गोविदाङ्पति मरीचिर्दमनोहंस सुवर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृतः सर्वकः सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधिः अग्रणिर्ग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृत संप्रमर्दनः अह संवर्तको बृहन्नि निलयो धारणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृग्विश्वभुग्विभु सत्कर्ता सकृतः साधुर्जह्नुर्नारायणो नरः असंख्यो प्रमेयात्मा विशिष्ट सुष्टकृच्युछि सिद्धार्थ सिद्ध संकल्पः सिद्धिद सिद्धि साधनः वृषाहि वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो धर्ममानश्च विविक्तः श्रुतिसागरः शुभजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्ट प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः श्रीद्धस्पष्टाक्षरो मंत्र चन्द्रासुर्भास्करद्युति अमृतांशुद्भवो भानु शशबिन्दु सुरेश्वरः औषधं जगतः सेतु सत्यधर्म पराक्रम भूतभव्य भवन्नाथ पवनः पावनो नलः कामः कामकृतान्तात्तः कामः कामप्रदः प्रभु कामः कामकृन्कान्तः कामः कामप्रदः प्रभु युगात्कृत युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्दजित् इष्टो विशिष्ट शिष्टेष्ट शिखण्डी नृहसो वृषः क्रोधः क्रोधकृत्कार्ता विश्वबाहुर्महीधरः अच्युत प्रथितः प्राणो प्राणदो वासवाजुनः
अपानिधिरधिष्ठानं प्रमत्तः प्रतिष्ठितः स्कंदः स्कंदरो धुर्यो वारदो वायुवाहनः वासुदेवो बृहद्भानु आदिदेव पुरंदरः अशोकस्तारणस्तारः शूरः सौरिर्जनेश्वरः अनुकूलः सतावर्ता पद्मी पद्मनिभीक्षणः पद्मनाभो रवीन्द्राक्ष पद्मगर्भ शरीरभृत महर्दधिर्विधुर्तात्मा महाक्षो गरुडध्वजः अतुलः सर्वो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितोर्मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मितासनः उद्भवक्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थान स्थानदो ध्रुवः परम दर्धी परम स्पष्ट तुष्ट पुष्ट सुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्म विदुत्तमः वैकुंठं पुरुषः प्राणः प्राणदः प्राणवः पृथु हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तार स्थावर स्थाणु प्राणं बीजमव्ययम् अर्थोनर्थो महाकोशो महाभोगो महाधनः अनिर्विडस्थविष्टोर्भु धर्मयुपो महामखः नक्षत्रनेमिर्नक्षत्रे क्षमः क्षामः समीहनः यज्ञयुग्यो महेज्यश्च क्रतुः सन्त्र शताङ्गतिः सर्वदर्शे विमुक्तात्मा सर्वज्ञो ज्ञानमुक्तमम सुव्रतः सुमुखः सूक्ष्म सुघोषः सुखदः सुहृत् मनोहरो जित्क्रोधो वीरबाहुर्विदारणः स्वाप्ननः स्वसो व्यापी नैतात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुब्ध धर्मकृत धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभत्सनेमि सत्वत्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरः उत्तरो गोपतिर्गोप्ता ज्ञानमज्ञ पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः पुरजित्पुरुषोत्तमः विनियोजयः सत्यसन्धो दशार्हः सात्वतान्पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा महोदधि सयोन्तकः अजो महार्ह स्वाभाव्यो जितामित्र प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत महावराहो गोविन्द सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्र गदाधरः वेदः स्वाङ्गोजितः कृष्णो दृढः संकर्षणोच्युतः वरुणो वारुण वृक्षः पुष्कराक्षो महामनः भगवान् भगहानन्दी वनमाली मलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गति सत्तमः सुधन्वा खण्डपरात् सुरदा रुडो द्रविडप्रदः दिवस्पृकः सर्वज्ञाभ्यासो वाचस्पतिर्योनिजः त्रिसामा सामगः सामः निर्वाणं भेषजं विशक संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृच्छ्वः श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमतान्वरः श्रीधः श्रीसः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वच्छः संगः सतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः उदृढः सर्वतः चक्षुर्निरीशः शाश्वतस्थिरः भूषयो भूषणो भूर्ति विशोकः शोकनाशनः अचिर्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमि निहावीरः सौरिः सुरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृतः ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मयज्ञो ब्रह्मणप्रियः
महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः तव्यस्तव प्रिय स्तोत्रम स्तुति स्तोता रणप्रियः पूर्णः पूर्णैता पूर्णः पूर्णकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सुरसेनो यदुश्रेष्ठा सन्निवास सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो वृत्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः सतमूर्तिः सताननः एको नैकः सबः कः किं यतः तत्पदमुत्तमः लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वारागञ्चस्तनाङ्गदी वीरः वेशमः शून्यो घृताशीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकृक सुमेधा मेधजो धन्य सत्यमेधा धराधरः त्रिजो वृषोद्युतिधरः सर्वशस्त्रभृताङ्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहु चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दोरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोकसारंगः सुतन्तस्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः आर्को वाजसनः शृंगी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधि कुमुदः कुन्दरः कुन्दः पर्जन्यपावनो नीलः अमृतांशो अमृतवपु सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिञ्छत्रुपावनः न्यग्रोधो दुम्बरो स्वस्थः चाडुरान्ध्र निषूदनः सहस्रार्ची सप्तजिह्वः सप्तधा सप्तवाहनः अमूर्तिरनघो चिन्त्यो भयकृतभयनाशनः अणुर्बृहत्कृशः स्थूलो गुणभृन्निर्गुणो महान् अघृतः स्वघृतः स्वास्थ्य प्राग्वंशो वंशवर्धनः भारभृत कथितो योगी योगी स सर्वकामदः आश्रमः श्रमणः क्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियार्होर्ह प्रियकृत प्रीतिवर्धनः विहाय सद्गतिर्ज्योतिः सुरुचितुर्भुग्विभु रविर्विलोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विरणः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुः स्वस्ति दक्षिणः अरौद्रः कुण्डलिः चक्री विक्रमूर्जितशासनः शब्दात्तिगः शब्दसः शरीरः सर्वरीकरः अक्रूरः पेशलो दक्षिणो दक्षिणः क्षमिडाम्बरः विद्यवत्तमो विद्भयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतः पुण्यदुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तर्षि जितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन्मार्दि भीमो भीमपराक्रमः आधारनीलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्राणवः प्रणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेत्कात्मा जन्ममृत्यो जरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रतितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृदः यज्ञकृतः यज्ञे यज्ञभुक् यज्ञसानधः यज्ञान्तकृत यज्ञगुह्य मन्नमनान्द एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितिसः पापनाशनः शङ्खभृन्नन्दकी चक्रे सारङ्गधन्वा गदाधरः रथाङ्गपाणिरथोभ्यः सर्वप्रहणयायुधः ॐ नमः इति इतिदं कीर्तनीयस्य केशवस्य महात्मनः
नाम्नां सहस्रं दिव्यान् नामशेषेण प्रकीर्तिमम् य इदं शृणुया नित्यं यश्चापि प्रकीर्तये न शुभं प्राप्नुयात् किञ्चित् सोमूत्रेह च मानवः वेदान्तको ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धन समृद्ध तामुक्षुद्र सुखवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्म मथार्थी चार्थमाप्नुयात् कामान वाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम् भक्तिमान् यः सदोत्थाय शुचिस्तः गतमानसः सहस्रं वासुदेवस्य नाम्नामेत प्रकीर्तयेत् यः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यतेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यतः रोगात् बन्धो मुच्यत बान्धनात् भयात् मुच्यते भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतीतरत्यासु पुरुषः पुरुषोत्तमम् तुमन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा यतिब्राह्मः सनातनम् न वासुदेवभक्तानां शुभं विद्यते क्वचित् जन्म मृत्यु ज्वरा व्याधिर्भयं नैवोपजायते इमं स्तवं धीयानः श्रद्धा भक्ति समन्वितः युज्येतात्मा सुखं शान्ति शीघ्रते स्मृति कीर्तिभिः न क्रोधो न च मात्सर्य न लोभो न शुभामतिः भवन्ते कृतपुण्यानां भक्तानां पुरुषोत्तमे द्योषचन्द्रार्क नक्षत्रा खंदिशो भूर्मदोदधि वासुदेवस्य वीर्येण विघ्रितानि महात्मनः ससुरासुरगन्धर्वं क्षयसोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं घृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्पते आचार प्रभुवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जंगमा जंगमं चेदं जगन्नारायणोद्भवम् योगं ज्ञानं तथा साख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वजनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोक्यान् व्याप्य भूतात्मा भुक्तं विश्वभुगव्ययः इमं तं भगवतो विष्णुर्व्यासेन कीर्तितं पठेत् यः इच्छितः पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् इति श्री विष्णुर्दिव्यसहस्रनाम स्तोत्रं सम्पूर्णम् हरिः ओम्।